यस्यैव स्फुरणं सदात्मकतया कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणात् यत् साक्षात्करणात् भवेन्न पुनरावृत्तिर्भवाम्भो निधौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। ओ भगवन् ह्यः अस्माभिः शिवस्य परमेश्वरस्य सर्वात्मकत्वं मीमांसितं। तत्र कश्चित् कुत्सितम् अकुत्सितं गर्हितम् अगर्हितम् इति पदयोः विभ्रमः सञ्जातः। तत् स्पष्टीकार्यम्। प्रसरोन्मेषदशा शिवस्य प्रसरोन्मेषदशा गर्हितं कुत्सितं वा मन्यते। श्रूयते न वा? श्रूयते श्रूयते चरण। तत्र प्रसरदशायां स्वात्मविश्रान्तिदशा अगर्हितम् अकुत्सितं तद्व्यतिरिक्तं गर्हितं कुत्सितं उभयत्र शिवस्य व्याप्तिः समानतया भवति इति तत्र विवेचनायाः अभिप्रायः आसीत्। अद्य व्याकरणमते किञ्चित् दूषणम् अनुद्य अनेन शिवदृष्टिकारेण सोमानन्दपादेन स्वमतं स्थाप्यते। किन्तु अत्र इत्येव ज्ञातव्यं यत् व्याकरणमतम् अपि त्रिधा भवति। नागेशभट्टस्य, भर्तृहरेः, अपरकय्यट प्रभृतीनां। तत्र यन्मतं दूषितं तत् केवलं पश्यन्ती दशा इत्यस्यैव खण्डनं कृतं। ये पश्यन्ती दशायाम् एव परास्थितिं मन्यन्ते वैयाकरणाः, तेषां मतं असत्कृतम्। अतः अत्र कोऽपि वितण्डा विवादः वा नास्ति। द्वितीयमादिकम् अथास्माकं ज्ञानशक्तिः या सदाशिवरूपता वैयाकरण साधूनां पश्यन्ती सा परास्थितिः। अस्माकं नाम आगममतावलम्बिनां या ज्ञानशक्तिः सदाशिवरूपता मन्यते सा एव वैयाकरण साधूनां पश्यन्ती परास्थितिः मन्यते। अत्र वैयाकरण साधूनां साधु इति पदे घटोत्पल्लेन जाड्यत्वम् आशङ्क्यं काक्वा साधुत्वम् इति निरूपितम्। तत् केवलम् एतेषां सांप्रदायिकः विवादः वर्तते। वस्तुतः विवादः भेदः नास्ति। वैयाकरण साधूनां पश्यन्ती सा परास्थितिः इत्याहुस्ते परं ब्रह्म यदनादि तथाक्षयं तदक्षरं शब्दरूपं सा पश्यन्ती पराहि वाक्। व्याकरण मते येषां साधूनां मते येषां भटोत्पल्लाः साधु इति काकुक्त्या सोमानन्देन साधु इति पदं काक्वा व्यवहृतं। वस्तुतः ते असाधवः नाम जाड्यत्वं, येषां जडत्वं। यतो हि येषां मतं निराकर्तव्यं तेषां किञ्चित् अपकर्षः परिभाव्यम्। इत्याहुस्ते परं ब्रह्म यदनादि तथाक्षयं तदक्षरं शब्दरूपं सा पश्यन्ती पराहि वा। ते वैयाकरणाः परं ब्रह्म यदादि और अक्षयम् अक्षरम् इति मन्यन्ते, प्रतिपादयन्ति। तदक्षरं शब्दरूपं तदक्षरं शब्दरूपं शब्दब्रह्मवादिनः भवन्ति मे। त एव आत्मा सर्वदेहे देह व्यापकत्वेन वर्तते। अतः सा पश्यन्ती पराहि वाक् एवमात्मा यदुक्तं तथा च एवमाहुरिति इत्याहुरिति यदनाद्यनन्तं च परं ब्रह्म चिद्रूपं तदक्षरं निर्विकारं शब्दरूपं सैव च पश्यन्ती संज्ञा परावाग् भवति। वाग्रूपतां विना परब्रह्माञ्चित् प्रकाशो परब्रह्माख्य चित् प्रकाशोऽपि न प्रकाशेत। वाग्रूपणां यतो येषां मते सर्वेषां वाग्रूपता एव मन्यते। सर्वत्र
वाचाम एव सर्वरूपता यत् जगति प्रक्रिया शब्दभिरेव निरूप्यते, शब्दभिः एव। तो वाचं बिना चिद्रूपत्वम् अरूपकं तस्य पश्यन्ति विना न सिद्ध्यति, वाचं विना न सिद्ध्यति। तावद् यावत् पराकाष्ठां परा इति उभयं स्वीक्रियते वा, एक एव स्वीक्रियते वा? कैश्चित् पश्यन्ति वाक् एव स्वीक्रियते, परावाक् न स्वीक्रियते। ते हरिभर्त्र्यादय भर्तृहरिणा त्रीणि एव स्वीकृतं। नागेशभट्टः यतो हि आगमिकः, तस्य मते परावाक् परमेश्वरेण अविनाभूता, परमेश्वरेण एकतां प्राप्ता, अतएव सा वाक् परावाक् पृथक् न उल्लिखिता। और येषां कैयटादीनां मतेपि त्रीणि एव सन्ति। वैदिकेषु तु 4 वाक् परिमिता पदानि इति प्रसिद्धं वर्तते। इदानीं अत्र तस्या एव परावाचः पश्यन्ति इति संज्ञा इत्येव अवगम्यते। पश्यन्ति वाक् एव, येषां मते पश्यन्ति वाक् एव भवति, मध्यमा भवति, वैखरी वा भवति। परावाक् ज्ञप्ति मात्रत्वात् परायाः उल्लेखः नास्ति। पश्यन्ति एव परा भवति इत्येतेषां मते। सैव च पश्यन्ति संज्ञा परावाक् प्रकाशनम् उच्यते। वाग्रूपतां विना स एव च आत्मा इत्याह। स एव आत्मा यः अन्तः पश्यन्त अन्तः PDF अत्र न दृश्यते। एकनिमेषः स एव आत्मा सर्वदेह व्यापकत्वेन वर्तते, अन्तः पश्यद अवस्थैव चिद्रूपत्वम् अरूपकम्। सर्वदेह व्यापकत्वेन स एव आत्मा वर्तते, चिद्रूपत्वम् अरूपकम्। अरूपकं नाम चिद्रूपत्वं, यतो हि चैतन्यं रूपादि अतीतं भवति, अतैव वाग्रूपता चेत् उत्काम्येद् अवबोधस्य शाश्वती न प्रकाशः प्रकाशेत सा हि प्रत्यवमर्शिनी। अरूपताम् इति भर्तृहरिणा एवं निरूप्यते। अच्छा। तावद् यावत् पराकाष्ठा यावत् पश्यन्त्यनन्तकम् अक्षादिवृत्तिभिर्हीनं देशकालादिशून्यकं सर्वतः क्रमसंहार आकारवर्जितं ब्रह्मतत्त्वं पराकाष्ठा परमार्थस्तदेव सः। स्पष्टं। क्षादिवृत्तिभिः हीनं देशकालादिशून्यकं सर्वतः क्रमसंहार मात्रम् आकारवर्जितं। क्रमसंहार क्रमः भवति वाच्यवाचकानां देशकालानुरोधी क्रमः। देशकालादि अवच्छिन्नानां क्रमः, वाच्यवाचकानां क्रमः। क्रमसंहार मात्रम् आकारवर्जितं। यत्र क्रमः देशकाल इति संबंधी वाच्यवाचकानां क्रमः संगृह्यते बीजासंहारः भवति, यस्मिन् निविष्टः भवति, तत् संहार मात्रम् आकारवर्जितं। तत्र आकारादिकं किमपि न भवति। ह्रस्व दीर्घ अणु इत्यादि आकारः न भवति। तत् ब्रह्मतत्त्वं पराकाष्ठा परमार्थः तदेव सः। तद् ब्रह्मतत्त्वं पराकाष्ठा भवति, तस्मात् परतरं किञ्चिदपि नास्ति। परमार्थतः तदेव सः नाम आत्मा।
आस्ते विज्ञान रूपत्वे सशब्दो अर्थ विवक्षया मध्यमा कथ्यते सैव बिंदुनाद मरुत्क्रमात्। एतावता पश्यन्ति परिभाषिता। पश्यन्त्यां पश्यन्त्यां संघृतक्रमा भवति। पश्यन्ति संघृतक्रमा। संघतक्रमः क्रमः नाम वाच्यवाचकानां देशकालान्तरवर्तीनां संघृतं भवति। क्रमः यस्मिन् संघृतं भवति तस्य पश्यन्ति इति नाम। इदानीं मध्यमा वाक् परिभाष्यते। आस्ते विज्ञानरूपत्वे सशब्दो अर्थविवक्षया मध्यमा कथ्यते सैव बिन्दुनाद मरुत्क्रमात्। विज्ञान रूपत्वे यदानीं साइव पश्यन्ति शब्दार्थयोः शब्दार्थ विवक्षया नाम शब्दः अर्थयोः शब्दार्थयोः ईषत् वाच्यवाचकानां किंचित् पार्थक्यं भवति। मध्यमा सैव बिन्दुनाद मरुत्क्रमात्। बिन्दुनाद मरुत् प्राण इति क्रमेण सा एव वाक् मध्यमा इति नामधेया जायते। मध्यमा बुद्धि संस्था। सम्यक् अवगतम्? संप्राप्ता वक्तृकुहरं किञ्चित् पृच्छते बिन्दुनाद योः यः उत्क्रमः तस्य किं तात्पर्यं पुनः एकवारं प्रतिबोधनीयः वयं। बिन्दुः नाद सर्वादौ नादः मरुत् नाम प्राणः। बिन्दुर्नादः सच्चिदानंद विवाह सकलात् परमेश्वरात् आसीत् शक्ति ततो नादः नादः बिन्दुः और तदनन्तरं प्राणः। बिन्दुः भवति, नादः भवति, बिन्दुः भवति, ततः मरुत् नाम प्राणादीनाम् उत्पत्तिर्भवति। मध्यमा दशायां बिन्दु नाद मरुत् नाम प्राणशक्तिः। प्राणशक्ति निबंधना तत्र वाक्यपदीये वर्तते। संप्राप्ता वक्तृकुहरं कंठादिस्थान भागशः वैखरी कथ्यते सैव बहिर्वासनया क्रमात्। बहिर्वास ये जातं बिन्दुनाद क्रमः सम्यक् अधिगतम्। ज्ञातं। बिन्दुनाद मरुत्क्रमात् सा पश्यन्ति संप्राप्ता वक्त्रकुहरं योज्यं। सा एव बिन्दुनाद मरुत्। तत्र बिन्दु इति यतोहि अत्र शब्दो अर्थ विवक्षया इत्यस्य प्रसंगः चलति। तो बिन्दु नाम अर्थः, नादः नाम शब्दः। शब्दार्थयोः मरुत् नाम प्राणवायु प्राणशक्तिः। तेन ऊर्ध्वं गच्छति उद्गच्छति। एवं क्रमेण वक्त्रकुहरं प्राप्तं कंठादि स्थानभागशः सा एव मध्यमा वाक् वैखरी इति नामधेया भवति। कथं भवति? बहिर्वासनया क्रमात् पश्यन्ति मध्यमा इति क्रमात् मध्यमा वाक् भवति, वैखरी वाक् भवति। वासनया क्रमात् वासना तत्र विवक्षा एव। वासना नाम विवक्षा। वक्तुम् इच्छा वक्तुं वासना भवति, विवक्षा नाम। तेनैव क्रमात् सा कंठादि संबंधेन वैखरी भवति, वैखरी जायते। घटादिरूपैर्व्यापृता गृह्यते चक्षुरादिना यस्मात् तैरुच्यते सद्भिर् एवं वस्तु प्रवृत्तये। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। घटादिरूपैर्व्यावृत्ता गृह्यते चक्षुरादिना सा एव वैखरी वाक् बहिः वासनया घटादिरूपैर्व्यावृत्ता चक्षुरादिना गृह्यते। तस्मात् तैरुच्यते सद्भिर् एवं वस्तु प्रवृत्तये वाचां बहिर्गमनं भवति, व्याप्तिर्भवति। सद्भिरेवं वस्तु प्रवृत्तये। तथा न च घटादि प्रत्ययो लोक व्यवहारे अस्ति यो वाचक शब्दानुगम वर्जितः। यतोहि वैखरी वाक् घटादिभिः वाच्यैः एकतां प्राप्तः तेषां वाच्यं घटादिभिः संयुक्तः और वस्तु प्रवृत्तये अर्थात व्यवहार सिद्धये
भवति संभवति अनादिनि इदानीं वाक्यपदीयम् इत्यस्मात् उदाह्रियते अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति अस्य अर्थस्तु स्पष्टं सर्वेषां न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादरिते शब्दब्रह्मणे निष्णात परब्रह्मादि गच्छति ये केवलं श्लोकार्धम् अर्धं कृत्वा प्रस्तुतम् न सोऽस्ति प्रत्यय लोके यः शब्दानुगमादरिते शब्दब्रह्मणे निष्णात परब्रह्मादि गच्छति अविभागात् पश्यन्ति सर्वतः संगतक्रम इत्यादि वाक्यरचनैः तैरेवं तैः नाम वैयाकरणैः शाब्दिकैः एवं प्रतिपादितं तद्विचाराय राद्धान्ताः सम्प्रत्येव विधीयते सम्प्रति एवं विधीयते आदौ सम्प्रति एष विधीयते आदौ तावद् इन्द्रियत्वे स्थिता वाक् कर्म संज्ञिते अत्र मुख्यं प्रयोजनं वैयाकरणानां निराकरणं नास्ति वैयाकरणानां खण्डनं नास्ति मुख्यं प्रयोजनम् अग्रे अस्य द्वितीयानके सर्वान्ते वक्ष्यति यद् शिवस्य परमेश्वरस्य सर्वात्मत्वम् एव तावत् साधनीयम् ये पश्यन्ति दशा परिमिताः पश्यन्त्यां वाचां त्रेधा वाक्तत्वम् इति प्रतिपादयन्ति शाब्दिकाः तेषां मते अद्वैते हानिः भवति अद्वैते ब्रह्मणि शिवस्य सर्वात्मत्वे संकोचः समायाति अवच्छेदकत्वं भवति आपद्यते अतएव येषां मतं निराक्रियते तद्विचाराय आदौ वाग् इन्द्रियत्वे स्थिता वाक् कर्म संज्ञिते तद्विचाराय राद्धान्ता सम्प्रत्येष विधीयते तो वाक् इति ये कर्मेन्द्रिय एव वाक् कर्मेन्द्रिय एव वर्तते येषां मते तस्यात्मता ब्रह्मता वा वक्तुं शक्या न साधुभिः इन्द्रियत्वेपि सामान्ये पाण्यादिर्ब्रह्मता न किम् यथा वाक् पाणिः पादः उपस्थ पायुः इत्यादीनाम् इन्द्रियत्वं भवति तदैव वागिन्द्रियं वाक् च इन्द्रियमात्रं तो अत्र यदि वाचां ब्रह्मत्वं वागेन्द्रियस्य ब्रह्मत्वं शाब्दिकाः स्थापयन्ति तर्हि पाण्यादेर्ब्रह्मता कथं न स्थाप्यते अर्थात् यदि वाचः साधुभिः वैयाकरणैः वाचां कर्मेन्द्रियत्वं मन्यते कर्म संज्ञिते वाग् तर्हि बुद्धिः इन्द्रियत्वेपि इन्द्रियत्व सामान्ये पाण्यादेरपि ब्रह्मता स्यात् तत्र चेत् सूक्ष्मकलना सर्वत्र कलनाग्रतः कलना किं वो कलनाग्रतः अंतःक्रमो हृदादेश्चेत् प्राणादेः किं न सत्यता अब यदि एवं स्यात् यदि शाब्दिकः एवं ब्रूयात् यदि सूक्ष्मकलना सर्वत्र कलनाग्रतः स्थूलात् सूक्ष्मं सूक्ष्मात् सूक्ष्मतरम् इति क्रमेण अस्य भवति कर्मेन्द्रियाणि तर्हि प्राणादेः किं न सत्यता प्राणादीनामपि तथात्वं कथं न स्यात् सर्वस्थान प्राणस्य प्रेरकत्वं भवति वागादिन्द्रियाणां चक्षुरादीनां तो प्राणस्यापि सूक्ष्मता कथं प्राणस्यापि सत्यता कथं न भवति सर्वस्य अंतःपरामर्श पूर्णता अस्ति नहीं श्रीचरणः किं प्राणादेः किं न सत्यता इति आक्षेपस्य को अभिप्रायः सत्यत्वं न स्वीक्रियते वा वैयाकरणैः स्वीक्रियते न तावत् अच्छा प्राणादि यदि इन्द्रियाणाम् अपि सत्यत्वम् इन्द्रियाणां ब्रह्मरूपत्वं यथा वाचः तर्हि अच्छा वाग् भिन्नानां सर्वेषां वाग् विवर्तः इति वा एवम् अंतःक्रमे हृदादेश्येत् यदि ये वागादीनां प्राणस्य ध्यानावस्थायां
किं कथयति भवतः PDF नास्ति किम्? इदं न दृश्यते वा? अहं दर्शयन् अस्मि, पुनः दर्शयामि एकनिमेषम्। कदाचित् अत्र आगतं दृश्यते वा? शरण पुस्तकं दृश्यते वा रामसरायजी? हाँ दृश्यते दृश्यते अवलोक्यते। सतीश महोदय एतेषां सोमानंद महाभागानां कः सिद्धान्तः तावत् अवधारणीयः अन्यत्र करिष्यामः यथा अनुवादः यदि न क्रियते अन्य सिद्धान्तः परन्तु कः सिद्धान्तः इति प्रश्नः क्रियः शिवाद्वैत इति तावत् सोमानन्देन शिवाद्वैतं शिवस्य एव सर्वात्मभावः स्थादनीयम्। अग्रे परायां सप्तमे तृतीये आहनिके अनेन सर्वं या काचन विप्रतिपत्तयः उपतिष्ठन्ति ताः सर्वापि तत्र प्रत्याचष्टाः। यतोहि वैयाकरणमते तत्र अग्रेपि वक्ष्यति स्वानुभूतैकवेद्यत्वम् अत्र प्रमाणं भवति। आगमिकाः स्वानुभवैकवेद्यत्वमपि प्रमाणम् इच्छन्ति। आगतं PDF तत्र तु न दृश्यते। न दृश्यते वा? सर्वेषां दृश्यते चरण। कदाचित् तत् भवतां किञ्चित् पिन् कृतं स्यात्, अतः न दृश्येत। अहं पठामि वा? आगता अंतःक्रमो हृदादेशे प्राणादेः किं न सत्यता सर्वस्य अंतः परामर्श पूर्णतास्ति प्रवर्तने। सर्वस्य न हि पश्यन्त्याम् अभिमतावस्थायां शब्दस्यैव शब्दार्थस्यापि न परामर्शः केवलम् अभेदेन इति सर्वं तथा स्यात्। प्राणापान समानोदानेऽपि हृदाद्याक्रमणात् सत्यता स्यात्। सर्वस्य चार्थस्य प्रवृत्तिकाले अन्तः परामर्शोऽस्ति। यदि कथयति यदि सूक्ष्मता स्थूल सूक्ष्मतारतम्येन पाण्यादेरपि ब्रह्मता सिद्ध्येत ब्रह्मते तो तर्हि प्राणादेः अपि हृदादेः अंतःक्रमो हृदादेः प्राणादेः अपि सत्यता किं न स्यात्। यतोहि सर्वस्य अन्तः परामर्श पूर्णता प्रवर्तने भवत्येव। अतः वाचः सिद्धि प्रदत्वादिना उत्कर्ष इत्याह। तत्र शुचरण हृदादि आक्रमणात् तत् किं भवति? हृदादि आक्रमणम् इति हृदादि आक्रमणात् सत्यता आक्रमणात् प्राणापान उदान समानादीनां हृदये येषां संचारः भवति। संचारात् अतः वाचः सिद्धिप्रदत्वादिना उत्कर्ष इत्याह। अत्र उपासनया सिद्धिः देवता योगिता इति चेत् योगशास्त्रेषु सर्वेषां देवता सिद्धियोगिता। ये वाचम् उपासते तेषां तद्विदां सिद्धिरुक्ता। वागीश्वरी च अधिष्ठात्री देवता तत्रास्ति इति सा सत्या। इत्येतदपि न योगशास्त्रादिषु अधिष्ठातृदेवता करणानां महाभूतानां च धारणावशात् सिद्धयोऽपि ततस्तत्रापि प्रसंगः। उपासना ये प्राणस्य सत्यता इति एनं साधयति। उपासनया सिद्धि देवता योगिता इति चेत् सिद्धि वाचः सिद्धि प्रदत्वादिना उत्कर्षः। अन्य करणान्नपेक्ष्य वाचां सिद्धि जपादिभिः आम्रेडनादिभिः वाचां सिद्धि भवति, वाक् सिद्धिर्भवति। तत्र उपासनया सिद्धिर्देवता योगिता इति चेत् वाचां ये अस्याभिप्रायः यत् वागिन्द्रियस्य अपि अन्य करपादादिवत् इन्द्रियत्वम् एव। अतएव अस्य ब्रह्मता नास्ति। वादी नहीं सिद्धांती शैवः पृच्छति यत् प्राणादीनामपि अन्तःकरणे संचारः वर्तते
तेषामपि योग्यता स्यात्। तस्मात् हिरण्यगर्भादि योगसाङ्ख्येतिहासतां विहाय शास्त्ररचना जातुचित् न विराजते पाण्यादि इन्द्रियवन्नैतद् ब्रह्मवागिन्द्रियं भवेत्। तो अनेन पाण्यादिवत् वागिन्द्रियं पाण्यादि इन्द्रियवत् एतद् ब्रह्मत्वं ब्रह्मत्वं एतद् न भवति विहाय शास्त्र। तस्माद् हिरण्य तेन एतन मंतव्यम् इत्याह। तस्माद् हिरण्यगर्भादि योग सांख्येतिहासतां विहाय शास्त्र रचना जातुचित् न विराजते। तस्माद् ब्रह्मादि प्रणीत योग शास्त्र सांख्यानाम् इतिहास रूपं तदुक्तम अर्थं प्रपञ्चयत् शास्त्रं कार्यं तदितिहासात्मतां विहाय स्वमनीषिकया शास्त्र रचना न शोभते। एवं च यथा पाण्यादि इंद्रियमनादि शास्त्र सिद्धत्वात् न ब्रह्मरूपेण युक्तं विरच्यते अपितु तदनुसारेणैव तथा वागपि। इतर इंद्रियेभ्यः वाचि किमपि वैशिष्ट्यं नास्ति। एतावता येन शैवशास्त्रिणा प्रतिपादितम्। सांख्यादेरपि कथमनादित्वम् इत्याह। अतोच्यते प्रक्रियासौ सांख्यादिरचितानसा तत्त्वोन्मेष प्रसरणे भवेत् संबंध भागिनी। द्वित्रिः श्लोकानां संगति एवमेव लगति। यतो भवन्मते तिलशोऽपि युक्ति साधिते न कथंचन उपलब्धिरुच्यते तस्मात् विमर्शानु अग्रे पठ्यताम्। अथोच्यते विमर्शानुभवेनेषा यथा वाक् प्रथमं श्रिता लक्ष्यते बोधरूपेण न तथा चरणादिकम् इति चेत् चर्च्यतां तावत् पश्यन्ति युज्यते यथा। विमर्शानुभवेनेषा यथा वाक् प्रथमं श्रिता सांख्यादि सिद्धान्तेषु वाक्क्रमेन्द्रिया इत्यादीनां या रचना सामान्यत्वेन वर्ण्यते वाक् प्रथमं श्रिता लक्ष्यते बोधरूपेण। तत्र वाचां प्रामुख्येनैव सर्वेषाम् इतराणाम् इन्द्रियाणां वाचाम् अपि वाक्कर्मेन्द्रियाणां प्रणेत्री सम्बन्धकल्पनां मात्रम् एतत् न ये केवलं तत्र वाचां प्रामुख्येनैव प्रथमं श्रिता एव बोधरूपेण विमर्शानुभवः भवति चरणादिकं तथा न भवति इति चेत् ये अस्य वादी अत्र ये प्रतिपक्षः वर्तते न च प्रक्रिया परमार्थ विचारेषु संबंधतां याति तथा ही सर्वो अर्थाः संविधि प्रतिष्ठाम् उपयान्ति असंविधि असंत एव संविच्च विमर्श शून्या संविदेव न भवति। ततश्च समस्त तत्वसार रूपोऽयं विमर्शो अनुभूयमानो अभिलापमयः एव इति वाचा सह का स्पर्धा प्राण्यादीनाम् इदानीं वाचां प्राथम्यं भवति इति कृत्वा वाचाम् इतरेभ्यः इन्द्रियेभ्यः वैलक्षण्यं स्थाप्यते वादिभिः शाब्दिकैः। बोधमयो हि अर्थसत्ता प्रारम्भः बोधश्च विमर्शात्मा प्रथमं वाचैव अनुवृत्तो न तु पाणिपादादिना इति चेत् ये पूर्वपक्षं परिकल्प्य अत्र वादी यदि एवं ब्रूयात् कि बोधमयो हि सत्ता आरम्भः बोधः सत्तायाः अर्धसत्तायाः आरम्भः बोधमयः भवति बोधः विमर्शात्मा भवति प्रथमं वाचैव अनुविद्धः बोधः भवति न तु पाणिपादादिना इति चेत् तदेवमपि बोधो विमर्शात्मा वाङ्मय एव इति। एवमपि बोधः विमर्शात्मा वाङ्मय एव भवति आस्तां मन्यते तत् पश्यन्ति तावत् स्वरूपाविधानाभ्यां विचार्यतां यथा पश्यन्ति भवति पश्यन्ति त्वेन युक्तेव इत्यर्थः। तो अस्य आस्तां नाम आस्तां मन्यते तत् बोधः विमर्शात्मा भवति विमर्शात्मा वाङ्मय भवति इति चेत् तत् इदानीं तस्य प्रसंगः नास्ति पश्यन्त्याः प्रसंगः वर्तते। पश्यन्ति तावत् स्वरूपाविधानाभ्यां स्वरूपेण अविधानेन च विचार्यतां यथा पश्यन्ति भवति पश्यन्ति त्वेन युक्ता एव इत्यर्थः। पश्यन्ति वाचाम् इदानीं विवेचनं क्रियते। एतावता वागेन्द्रियस्य वाचां वाचः पाण्यादिवत्
पाण्यादिवत् इन्द्रियत्वं सामान्यं विधि साधितम् वादिना शाब्दिकेन यदुक्तं यत् वाचां प्राधान्येनैव सर्वं सांख्यादिशास्त्राणां प्रवृत्तिर्भवति तच्च तं प्रकरणं विहाय इदानीं स्वरूपा इदानीं पश्यन्ति परिभाष्यते स्वरूपम् अविधानं च तस्याः पश्यन्त्याः चर्चयितुम् आह वर्तमान समारूढ़ा क्रिया पश्यन्ति उदाहरता दृशे सकर्मको धातु किं पश्यन्ति इति कथ्यता पश्यन्ति इति शब्दस्य व्युत्पत्तिः उन्नते किं भवति श्रीचरणः यथा अहम् अवगच्छामि तत् सम्यक् वा इति एकवारं निवेदयामि तत् यदि वाक् ब्रह्म तर्हि वाक् किम् इन्द्रियरूपं वा इति एतावत्पर्यन्तम् उच्चारितम् इन्द्रियरूपं भवति इति उक्त्वा तर्हि पश्यन्ति रूपा वा सा इत्युक्त्वा इदानीं पश्यन्त्याः स्वरूपतः अभिधानम् इदानीं क्रियते इत्येवं वा? शोभनं स्वरूपम् अभिधानं च तस्याः पश्यन्त्याः चर्चयितुम् अग्रे वक्ष्यति वर्तमान समारूढ़ा क्रिया पश्यन्त्युदाहृताः पश्यन्ति क्रिया दृशे सकर्मकः धातु वर्तते किं पश्यन्ति इति कथ्यताम् शास्त्र तो गुरुतः ननु अग्रे अन्यतर दृशि धातु अत्र वर्तते वर्तमान कालारूढ़ा दर्शन क्रिया ही वागात्मक कर्तृनिष्ठा पश्यन्ति शब्दस्य अर्थः दृशि धातुः सकर्मकः दर्शन क्रिया दृशि धातुः वर्तते वर्तमान कालारूढ़ा दर्शन क्रिया वागात्मक कर्तृनिष्ठा पश्यन्ति इति शब्दस्य अर्थः दृशि धातुः सकर्मकः सकर्मक क्रिया इति दृश्यम् अत्र कर्म निरूपणीयं किं पश्यति इति अकर्म निरूपणीयं तदेव पर्यालोचयन्नाः यद् दृशि धातुः सकर्मकः वर्तते सकर्म धातु कश्चित् कर्म तु स्यादेव तदेव पर्यालोचयन्नाः यद्याभासान् बहिर्भूतान् सतोप्यसतोपि वा सत्यत्वे दर्शनभ्रंशो यसत्ये सत्यता अर्थ किं पश्यति किम अत्र कर्म निरूपणीयम् इति अत्र वर्तते तत्र उपनिषत्सु मंडल ब्राह्मणे ब्राह्मण ग्रंथेषु वाघैव पश्यन्ति वदति इति वाक्यम् उपलभ्यते वाघैव पश्यन्ति वदति तत्र पश्यन्ति इति सकर्म क्रियायाः वाक् वदति इत्यपि दर्शन और वचन क्रियायाः एकत्वम् अभिप्रेतं वेदे आर्षे अत्र तु यद्याभासान् बहिर्भूतान् सतोऽपि तत् भूतान् तत् सतोऽप्यसतोऽपि वा सत्यत्वे दर्शनभ्रंशो यसत्ये सत्यता कथम् अस्य कर्म किं निरूप्यते कर्म निरूपयन् कथ्यते यदि आभासन् घटपटादि रूपान् इदन्तया पश्यति तत्तेषां सत्यता विचारे सत्यता तावदसत्य विभक्तानि अरूपोपग्राहितात्मकं विवर्तम् इच्छद्भिः दर्शन भ्रंशभयात् न वाच्या यतोहि असत्ये सति दर्शन भ्रंशः भवति दर्शनं न भवति असत्ये पुनर्दृश्ये नासत्यार्थदर्शित्वे पश्यन्त्याः सत्यता योगः यदि असत्यं तर्हि पुनर्दृश्ये न असत्यार्थदर्शित्वे दृश्ये न असत्यार्थदर्शित्वे पश्यन्त्याः सत्यता योगः यदि पश्यति दृश्यत्वे सति अर्थदर्शित्वा तर्हि असत्यत्वं न स्यात् तस्य सत्यत्वमेव स्यात् यदि सत्यत्वं तर्हि दर्शनभ्रंशः यदि असत्यं विवर्तः इष्यते इति कृत्वा एवम् सत्येपि असत्यत्वं स्यात् असत्येव सत्यत्वं स्यात् इति असत्ये सत्यता कथं न कथमपि अविद्यावादोऽपि न युक्तः पश्यन्त्याः सत्यता योगः असत्ये पुनर्दृश्य पुनः अनुद्यतम् अस्य पुनः अनुपदा विधेय आनयामि पेज आनयामि यदि आभासान् बहिर्भूतान्
तत्सतः अपि असतोऽपि वा सत्यत्वे दर्शनभ्रंशो हि असत्ये सत्यता अस्य कथम्? अन्वयः ईदृशः भविष्यति यदि आभासान् बहिर्भूतान् आभासान् नाम पश्य दृश्यक्रियायाः कर्मभूतान् आभासाः कर्मभूता आभासा बहिर्भूता तो तत् सतोपि असतोपि सद्भूताः सद्रूपा भविष्यन्ति असद्रूपा वा भविष्यन्ति यदि सद्रूपाः तर्हि दर्शनभ्रंशः तेषां दर्शनं विवर्तम् इच्छद्वि दर्शनभ्रंशात् दृश्योच्छेद इत्यस्य संकेतः वर्तते यसत्ये सत्यतां कथम् यदि घटपटादिरूपान् इदन्तया पश्यन्ति तत्तेषां यदि स घटपटादीनां सत्यत्वं भवति असत्यत्वं वा भवति यदि सत्यत्वं तर्हि दर्शनभ्रंशः दर्शनक्रियायाः तत्र दर्शनक्रिया न भविष्यति न वाच्या विवर्तम् इच्छति विवर्तात् विवर्तिनां मते यदि घटादीनां सत्यत्वं नास्ति दर्शनभ्रंशः सत्यत्वं यदि दर्शनभ्रंशः नाम शिवेचरणः निवेदयामि इदानीं घटपटादयः यदि पश्यन्त्या भास्यन्ते भासमानानां घटपटादीनाम् इदन्तया भासमानानां यदि सत्यता तर्हि वस्तुतः ते तद्विवर्ताः वाग्विवर्ताः इति कृत्वा इदन्तया गृह्यमानाः वस्तुतः अन्यरूपतया गृह्यमानाः सन्ति अन्यरूपोपग्राहितया गृह्यमाणाः सन्ति अतः वस्तुतः ते असत्यः अतः सत्यतायाम् असत्यता ग्रहणं जायमानं वर्तते यदि असत्यपदार्थाः तर्हि तस्य दृश्यत्वम् अनुभूयते इति कृत्वा दृशि कर्मत्वम् अस्ति इति कृत्वा पुनः तस्य सत्यत्वम् आयाति इति असत्ये सत्यता सत्ये असत्यता इति नहीं दृश्य कर्म विधाने सत्यत्वं क्वचित् अनुभूयते दृश्य कर्मत्वेव सत्यता क्वचिदपि अनुभूयते अहं घटं पश्यामि घटस्यापि दृश्यकर्मता अस्ति कथं सत्यत्वम् अनुभूयते विवर्तम् इच्छद्भिः विवर्तो हि नाम अतस्मिन् तद्बुद्धिः असत् किम् अन्यथा प्रतीतिः तो विवर्तम् इच्छद्भिः तत्र किं भवति असद्ग्रहः भवति अविद्यमानेषु घटादिषु घटप्रतीतिर्भविष्यति तेन दृश्योच्छेदः दृश्यभ्रंशः और अन्यत्र ये असत्यत्वे एवं श्रीचरणः एकं निवेदयामि रामसराय महोदयः घटपटादीनाम् इदन्ता या वर्तते इदन्तया भासमानत्वं तत्तु असत्यमेव कुतः इत्युक्तौ वस्तुतः वाचः एव विवर्तास्ते वाग्विवर्तत्वात् अन्यथा रूपेण तेषां ग्रहणं जायमानं वर्तते इदन्तया ग्रहणं वर्तते इति कृत्वा सत्ये असत्य बुद्धिः जायमाना वर्तते पुनः असत्ये इत्युक्ते असत्पदार्थः इति यस्य इदानीम् इदम् असत्तु इति भासते तस्य दृश्यकर्मत्वे आगते पुनः सत्यत्वमेव आयाति इति कृत्वा असत्ये सत्यत्वम् इत्युच्यते सत्यत्वम् आयाति सत्यत्वे एवं विधे सत्यत्वे सति दृश्यभ्रंशः भवति एवं दृश्यभ्रंशः भवति असत्यत्ववादिनां दृश्यभ्रंशः भवति तो दृश्यभ्रंशभीत्या ये असत्यत्वम् इच्छन्ति तेषाम् असत्ये सत्यत्वं नास्ति विचारः चलति यत् अस्य पश्यन्ति क्रियायाः कर्म किं भवति कर्म एकवारं व्याख्यां पठामि रामसलय महोदयः पश्यन्तु यदि आभासान् घटपटादिरूपान्
इदन्तया पश्यति ये तत् तेषां सत्यासत्यता विचारे तेषां घटपटादीनां सत्यासत्यता विचारे सत्यता तावत् असत्यविभक्त अन्यरूपोपग्राहितात्मकं विवर्तविच्छद्भिः दर्शनभ्रंशभयात् न वाच्या सत्यता न वाच्या इत्यर्थः तेषां सत्यं विवर्ते एव हाँ असत्य विभक्त रूपा विवर्त एव नहीं, ये विवर्तम इच्छन्ति, ये एवं विधम विवर्तम इच्छन्ति तावद् असत्य विभक्तान् विभक्त अन्य रूपोपग्राहितात्मकं विवर्तम ये जनाः इच्छन्ति तद् दर्शन भ्रंश भयात् न वाच्या। तो हि तत्र दर्शनस्य भ्रंशः दर्शनस्य उच्छेदः भवति, असत्ये दृश्यम् उच्छेद्यते। असत्ये ये प्रथमा पंक्ति स्पष्टम् एवम् एवं सत्यता तावद् असत्य विभक्तानि अन्य रूप उपग्राहिता, यथा विवर्तवादिनां मते अविद्यावादिनां मते सर्वम् अविद्यकम् अविद्यमानं सत्यया प्रतीयते। एवं ग्राहितात्मकं विवर्तम विषद्भिः दर्शन भ्रंश भयात् न वाच्या, यतो हि तत्र दर्शनं श्रीचरणाः वाइस् ब्रेक् भवति, शब्दः असत्ये पुनः दृश्ये प्रथमे पक्षे सत्यत्वे सत्यता पक्षे दर्शन भ्रंशः भवति, असत्य पक्षे दृश्यभङ्गः भवति। एतावत् भवेत् वा पूजादिकं श्रीचरणानाम्? अच्छा, ये अग्रिमं पुस्तकम् अविद्यावादोऽपि न युक्त इत्याह। अविद्यावादः न युक्तः गृह्णाति अथा विद्या वा साप्य अस्याः कथमास्थितः सत्या ह्यसा वसत्या। सत्यत्वे दर्शनक्षतिः असत्ययापि सत्यस्य सम्बन्धः अतीव दुर्घटः। सम्यक् अस्ति। पश्यन्ति दशा मीमांस्यते। पश्यन्ति दशायां पश्यन्ति गृह्णाति अथ अविद्यया वा, यदि अविद्यया गृह्णाति ग्रहणं भवति घटपटादीनाम् इदन्तया, तो साप्य अस्याः कथमास्थिताः, साप्य अस्मिन् स्थातुं न शक्नोति। सत्या यसाौ असत्या वा, सत्या वा स्यात् असत्या वा स्यात् उभयत्र तत्र दुर्घटः। अस्य सत्यत्वे दर्शनक्षतिः असत्ययापि सत्यस्य सम्बन्धो अतीव दुर्घटः। तो सत्यत्वम् असत्यत्वं वा एकस्मिन् स्थले स्थातुं न शक्नुवन्ति। अनाद्य विद्यावशात् वेदान्ति मतमपि विवर्तवादः अत्र अनाद्य विद्यावशादपि असत्य दर्शने मिथ्यात्वं तावद् अस्याः स्थितम्। अविद्ययापि न सम्बन्धो न तस्याः घटते। अविद्या हि अविद्यात्व अभ्युपगमादेव असत्या। न चासत्याया सम्बन्धो रूपश्लेषम् अयोमयः युक्तः। एतावता अस्य सत्यत्वम् असत्यत्वं वा मीमांसितम्। अन्ये के सन्ति? अद्य न च पश्यन्ति। अग्रिमो ये सम्पूर्णं प्रकरणं समाप्यते। अच्छा, द्वित्रा श्लोकावशिष्टा। एकनिमेषम् आनयामि। असत्या यदि पश्यन्ति ब्रह्मचित्रता अग्रे बहिर्भावान् विसृज्यादो पश्चात् पश्यति सात्विकीं सत्यासत्यसत्यानि विचित्रम् अविधीयते। पश्यन्ति यदि असत्या तत् पश्यन्ति ब्रह्मतत्त्वम् इत्याश्चर्य रूपता स्यात्। तो उभयथा पश्यन्ति इत्यस्य सत्यत्वम् और असत्यत्वं निरूप्य और उभयोः एकस्मिन् सत्यत्वे असत्यत्वे वा सम्बन्धः नास्ति,
अतएव ब्रह्मचित्रता तत्पश्यन्ति ब्रह्मतत्त्वम् इति आश्चर्यरूपता स्यात्। बहिर्भावान् विसृज्यादो पश्चात् पश्यति साधकिं सत्यासृजति असत्यानि विचित्रम् अविधीयते। यदि बहिर्भावान् विसृज्य पश्चात् सा किं पश्यति, यदि पश्य इति दृशि इत्यस्य कर्म एव नास्ति तर्हि किम् अवलोकयति। सत्यासृजति असत्यानि विचित्रम् अविधीयते। यदि सत्य असत्यानि सृजति तत् विचित्रम्। तो असंभवात् आश्चर्यं सत्कार्यवादो उपपत्तिः। सत्कार्यवादम् अपि अनेन प्रत्याचष्टम् और विवर्तवादः अपि प्रत्याचष्टम्। न च क्रीडार्थं वा अन्यथा। ये यथा कलिकासु वर्तते सृष्ट देवस्येषु स्वभावोऽयम् आप्तकामस्य का स्पृहा इत्यादि पश्यन्त्या हि येन दृष्टिकारेण पश्यन्त्या एव जगत्कर्तृत्वं स्वीकृतम्। पश्यन्ति दशायां पश्यन्त्याः एव एतावता पश्यन्ति दशायाः परमत्वं खण्डितम् अनेन। यद् व्याकरणमते सा पश्यन्ति परा मता इति प्रतिज्ञातं वैयाकरणेन तस्य एतावता खण्डनं कृतं। विवर्तवाददृशापि खण्डनं भवति, सत्कार्यवाददृशापि खण्डनं भवति और उभयोः यदि कदाचित् सम्बन्धः स्यात् तद् न घटति। सत्यत्वेपि दृश्यभङ्गः दर्शनभङ्गः, सत्यत्वे दर्शनभङ्गः भवति और अन्यथा तस्य सत्यत्वे असत्यत्वं सत्यत्वम् असत्यत्वम् इति अनयो असत्ये सति किं सत्यता नु किम्। यदि असत्यं तर्हि तस्य सत्यता न सिद्ध्यति। एवम् उभविधः परिणामवादः सत्कार्यवादः और अन्यत् किं विवर्तवादः। विवर्तवादिरीत्या अपि पश्यन्त्याः परमत्वम् अनेन न स्वीकृतम्। सोमानन्दपादे तत्सर्वं परायाः अग्रिमे आह्निके परायाः परमत्वं साधयितुम् आदौ ये वैयाकरणाः पश्यन्ति दशा परिमिताः सन्ति तेषां मतं निराकृतम्। किं भवति? न तु स्तुत्यं स्तोतुं निन्दा प्रवर्तते, न तु निन्द्यं निन्दितुम्। तत्र ये वैयाकरणानां जडत्वादिकानाम् आक्षेपः वर्तते तत् अग्रे तृतीये आह्निके शक्तेः आदौ शिवस्य सर्वात्मत्वम् और द्वितीये शक्तेः परमत्वम् इति। अर्थात् येषां मतेऽपि चत्वारि एव वाक्पदानि भवन्ति इति अग्रे वक्ष्यते। शोभन। इदानीं भवता अर्जनादिकं क्रियते? जी श्रीचरण। नारायण। ओम यस्यैव स्फुरणं सदात्मकत् असत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत्साक्षात् करणात् भवेन्न तस्मै श्री गुरुमूर्तये नमः। इदं श्री दक्षिणामूर्तये नमः। इदं श्री दक्षिणामूर्तये। ये विजय महाभागा कः के सन्ति? विजय गुप्ता इति नूतनतया सर्वदर्शन विभागे नियुक्ताः सन्ति। विजय गुप्ता इति एते सह सौरभ दुबे इति द्विवेदी महोदयाः एतेपि साहित्ये नवनियुक्ताः सन्ति। नरेश कुमार भैरवा इति व्याकरणे नवनियुक्ताः। राजू शर्मा इदानीं वनस्पति राजू सर्वे तो श्रीचरणानां शिष्याः। अच्छा, ये परिचिताः सन्ति। शोभनम्। अस्य अग्रे सुदर्शन महोदय। अच्छा, नारायण। प्रणमामि। ओम नारायण। प्रणाम।